महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। नमस्कार मित्रांनो, माझे नाव उत्कर्ष अनिल भटकर गोष्वायचा आहे। मी रत्नागिरी जिल्ह्यात कावडी गावामध्ये राहतो। मी जैतापूरचा राजा सार्वजनिक गणेश उत्सव मंडळाच्या राजश्रीह ऑनलाईन स्पर्धेत भाग घेणार आहे। मी तुमच्या समोर अथर्वशीर्ष साजरी करणार आहे। ओम भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमा शबीरजत्राः स्थिरैरङ्गे सुस्तुवा सस्तनूभिः पश्येमहे वैतम्यतायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न साक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ओम शांति शांति शांति। ओम नमस्ते गणपते तमेव प्रत्यक्षं प्रथमसि तमेव केवलं दत्तासि तमेव केवलम् असासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं भूतं लक्ष्मी सत्यं वक्ष्मि भवतमा अवोक्तारम् औषोतारम् अवतातारम् अवतातारम् मानुजानवशेषम् उपश्चातात् उपरस्तात् उत्तरातात् दक्षिणातात् औषधातात् अधरातात् सर्वतमां पाहि पाहि समतात् त्वं जन्मया त्वं सच्चिदानन्दः विद्योऽसि त्वं तत्क्षं त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं ततो जायते सर्वं त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं साहत्रयातीतः त्वं मूलाधारस्थितोऽसि त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायुः भूर्भुवस्वरं गणाधिपूरोच्चार्य वनाधिं तदनन्तरम् अनुस्वारस्वरेन्द्रस्तं रुद्रम् एकधर्मस्वरूपं गकारो पुररूपम् अकारो मध्यमरूपम् अनुस्वारस्वान्तरूपं बिन्दुरुत्तररूपम् आदसनादं संविदासनी एषा गणेशो विद्यागणपुरुषी नित्यद्गायत्री छन्दा गणपतिर्देवता। ओम गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं कुशनारिं गजन्दवरदं हस्तैरभिघ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तकन्नानुलिप्ताङ्गं रक्तपुष्पैः भूषितं वक्तावनं जगत्कारणमिच्छुतम् आविर्भूतं चतुष्टार जगते पुरुषात्मनम् एवं ध्यायति यो नित्यं स योगी योगिनां वरा। नमो गणपतये नमो गणपतये नमो गणपतये नमस्ते लम्बोदराय गदन्ताय विघ्ननाशिनी शिवस्वरे श्रीवत्समूर्तये नमः। एतमदर्शनेश्वरयोगे समहोया गणपते सर्वविघ्नेन भागिते पञ्चमापात् नमस्ते। सायं ध्यानो दिवसुतं पापं नाशयति प्रातर्ध्यानो रात्रिउतं पापं नाशयति सायं प्रापः अभावो भवति धर्मार्थकाममोक्षं च विन्दति। एतमतर्शेषान्यशेषान्योगी मुञ्जसति स पापयानं भवति सहस्रवर्धनाद्यं कामपदेत तेन साधयेन सवाग्निर्भवति सामान्यशयनापदि स विद्यावान् भवति इति वदनवाक्यं ब्रह्मण्यवर्णं विद्यात् नैनेति भवति समीयावान् भवति यो दक्षिणजयति सर्वांचि फलं प्राप्नोति तथाचिर्विजयति सर्वलभते सर्वलभते। अष्टो ब्राह्मणा सर्वग्राहितो सूर्यवज्रश्री भवति सूर्यग्रहमानज्ञा प्रतिमा सन्निधो वा जुक्तवान् युद्धमन्त्रो महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाभावात् प्रमुच्यते स सर्ववेद्यौति स सर्ववेद्यः य एवमेव पुनश्च सना भवतु सनो भुनक्तु सवीर्यं कर्वावहै तेजस्विनावतीतमस्तु वायुर्वेशावहै। ॐ भद्रं कर्णेभिः शृणुयामदेव देवहितं यदायुः सस्यन्योषवाः बृहस्पति शांति शांति।